जय मां वाराही गृहीतोग्र महाचक्रे दष्टो धृत वसुंधरे वराह रूपिणी शिवे नारायणी नमोस्तुते। मैं मां वाराही धाम का पीठाचार्य गिरजा प्रसाद शास्त्री यहाँ पर मां वाराही सप्तमातृकाओं में से एक देवी के रूप में विराजमान है, जो वराह भगवान की शक्ति रूपा है। आज दिनांक 22 जनवरी 2026 बार गुरुवार, तिथि चतुर्थी को मां वाराही धाम पर देवधाम के सौजन्य से चढ़ावा अर्पण किया जा रहा है। हमें जिन भी भक्तों के नाम और गोत्र प्राप्त हो चुके हैं, उन भक्तों के नाम और गोत्रों का उच्चारण करके चढ़ावा प्रारंभ किया जाएगा। मां वाराही आप सभी भक्तों की मनोकामना पूर्ण करे। मैं मां वाराही से यह प्रार्थना करता हूँ। जय मां वाराही। विष्णु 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 नमः परमात्मने श्री ब्रह्मपुराण पुरुषोत्तमाय तत्सत पृथिव्यां विष्णु प्रजापति क्षेत्रे जम्बूद्वीपे भरतखंडे आर्यावर्तक देशे हिमवत् पर्वसमीपे सप्तत्रेता द्वाप्रान्ते अष्टाविंशतमे कलयुगे तत्प्रथम चरणे प्रभुवादि षष्टि संवत्सराणां मध्ये वर्षे सिद्धार्थ नाम संवत्सरे उत्तरायणे माघ मासे माघ शुक्ल पक्षे गुरुवासरे चतुर्थतिथ्यायां सुपूर्णतिथौ मिठाई पौनास गोत्रोत्पन्नः नीरव हरीश कुमार दवे जजमान के द्वारा एक मिठाई। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा एक मिठाई। कश्यप गोत्रोत्पन्न वेणुधर पृष्टि जजमान के द्वारा एक मिठाई। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा एक मिठाई। पीला वस्त्र पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा एक पीला वस्त्र। कश्यप गोत्रोत्पन्न सुनील कुमार पांडे जजमान के द्वारा एक पीला वस्त्र। फूलों की माला। फूलों की माला। फूलों की माला। रामानुज गोत्रोत्पन्न अमृता नटराज जजमान के द्वारा एक फूलों की माला। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा एक फूलों की माला। कश्यप गोत्रोत्पन्न एलविना विनीता डिसूजा जजमान के द्वारा एक फूलों की माला। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि गोत्रोत्पन्न सत्य नारायणा जजमान के द्वारा एक फूलों की माला। कश्यप गोत्रोत्पन्न वेणुधर प्रुषटि जजमान के द्वारा एक फूलों की माला। कनवासा गोत्रोत्पन्न राओ चक्रधर जजमान के द्वारा एक फूलों की माला। कश्यप गोत्रोत्पन्न शिवानी पांडे जजमान के द्वारा एक फूलों की माला। कश्यप गोत्रोत्पन्न विश्व जजमान के द्वारा एक फूलों की माला। तुलसी की माला। कश्यप गोत्रोत्पन्न समीर विनोद राय भयानी जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न कृष्ण अरोड़ा जजमान के द्वारा एक तुलसी की माला। पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा एक तुलसी की माला। कौंडिन्य गोत्रोत्पन्न किरण बत्तुला जजमान के द्वारा एक तुलसी की माला। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न एलविना विनीता डिसूजा जजमान के द्वारा एक तुलसी की माला। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि सत्य नारायणा जजमान के द्वारा एक तुलसी की माला। नाना गोत्रोत्पन्न पारसमल गोलेचा जजमान के द्वारा एक तुलसी की माला। गर्ग गोत्रोत्पन्न विकास केडिया जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न वेणुधर पृष्टि जजमान के द्वारा एक तुलसी की माला। जमदग्नि गोत्रोत्पन्न मनीष कुमार माथोलिया जजमान के द्वारा एक तुलसी की माला। पारासर गोत्रोत्पन्न हुलास दुबे जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न विवेक राय नन चाहल जजमान के द्वारा एक तुलसी की माला। कोथानुला गोत्रोत्पन्न वेंकट कृष्ण मूर्ति कोना जजमान के द्वारा एक तुलसी की माला। उदालयस्य गोत्रस्य आशीर्वाद दास जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न सुनील विश्वास जजमान के द्वारा एक तुलसी की माला। जाह गोत्रोत्पन्न नकुल गोंटिया जजमान के द्वारा एक तुलसी की माला। एनी गाला गोत्रोत्पन्न रवि पट्टा जजमान के द्वारा एक तुलसी की माला। अलिमन गोत्रस्य धनश्री डेका जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न जसवंत भाई गाला भाई रावल जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न भूमिका सक्सेना जजमान के द्वारा एक तुलसी की माला। कृष्णात्री गोत्रोत्पन्न मेहुल जजमान के द्वारा एक तुलसी की माला। प्रजापति गोत्रोत्पन्न सूरज कुमार जजमान के द्वारा एक तुलसी की माला। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा एक तुलसी की माला। कमल का फूल। कश्यप गोत्रोत्पन्न समीर विनोद राय भयानी जजमान के द्वारा एक कमल का फूल। पांडु उलू गोत्रोत्पन्न ओमकर निरुदु जजमान के द्वारा एक कमल का फूल। पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा एक कमल का फूल। कौंडिन्य गोत्रोत्पन्न किरण बत्तुला जजमान के द्वारा एक कमल का फूल। गर्ग गोत्रोत्पन्न पलक तिवारी जजमान के द्वारा एक कमल का फूल। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न एलवीना विनीता डिसूजा जजमान के द्वारा एक कमल का फूल। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि गोत्रोत्पन्न सत्यनारायणा जजमान के द्वारा एक कमल का फूल। नाना गोत्रोत्पन्न पारसमल गोलेचा जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न श्रेयसी चंदा जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न वेणुधर पुरुषुटी जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न विवेक राय नन चाहल जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न विश्व जजमान के द्वारा एक कमल का फूल। प्रजापति गोत्रोत्पन्न सूरज कुमार जजमान के द्वारा एक कमल का फूल। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा एक कमल का फूल। की टोकरी, फूलों की टोकरी। पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा एक फूलों की टोकरी। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा एक फूलों की टोकरी। भूदेवी बौल मार्कंडे गोत्रोत्पन्न जिग्नेश जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न देवेंद्र कुमार वर्मा जजमान के द्वारा एक भूदेवी बौल। हर्षित राज जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न श्रुति सिंधु जजमान के द्वारा एक भूदेवी बौल। शिव गोत्रोत्पन्न अश्विनी मानवी जजमान के द्वारा एक भूदेवी बौल। जारोडिया गोत्रोत्पन्न विजय इंदर कुमार जजमान के द्वारा एक भूदेवी बौल। कौशल गोत्रोत्पन्न रोहित महाजन जजमान के द्वारा एक भूदेवी बौल। धनम कुल गोत्रोत्पन्न नागराजू जजमान के द्वारा एक भूदेवी बौल। कौंडिन्य महर्षि गोत्रोत्पन्न राकेश चेतन जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न समीर विनोद राय भयानी जजमान के द्वारा एक भूदेवी बौल। पांडु उलू गोत्रोत्पन्न ओमकर निरुदु जजमान के द्वारा एक भूदेवी बौल। पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा एक भूदेवी बौल। नायर नागवंशी कश्यप गोत्रोत्पन्न गोकुल are Nair जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न संतोष भोडा पटलू जजमान के द्वारा एक भूदेवी बौल। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि सत्यनारायणा जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न श्रेयसी चंदा जजमान के द्वारा एक भूदेवी बौल। कश्यप गोत्रोत्पन्न वेणुधर पृष्टि कश्यप गोत्रोत्पन्न वेणुधर पृष्टि जजमान के द्वारा एक भूदेवी बौल। कौंडिन्य गोत्रोत्पन्न जयंत हीरालाल दारके जजमान के द्वारा एक भूदेवी बौल। कोथानुला गोत्रोत्पन्न वेंकट कृष्ण मूर्ति कोना जजमान के द्वारा एक भूदेवी बौल। नारियल रामानुज गोत्रोत्पन्न अमृता नटराज जजमान के द्वारा एक नारियल। अलीमन गोत्रोत्पन्न शुभंकर जजमान के द्वारा एक नारियल। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा एक नारियल। कश्यप गोत्रोत्पन्न एलवीना विनीता डिसूजा जजमान के द्वारा एक नारियल। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि सत्यनारायणा जजमान के द्वारा एक नारियल। पाल काया गोत्रोत्पन्न महेश नक्का जजमान के द्वारा एक नारियल। कौंडिल्य गोत्रोत्पन्न जयंत हीरालाल दारके जजमान के द्वारा एक नारियल। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा एक नारियल। केसर जल, केसर जल। कश्यप गोत्रोत्पन्न एलविना विनीता डिसूजा जजमान के द्वारा 500 मिली केसर जल। पांडु उलू गोत्रोत्पन्न ओमकर निरुदु जजमान के द्वारा केसर जल। पौनास गोत्रोत्पन्न नीरव हरीश कुमार दवे जजमान के द्वारा केसर जल। रामानुज गोत्रोत्पन्न अमृता नटराज जजमान के द्वारा केसर जल। शिव गोत्रोत्पन्न बी इंदिरानी मगर राशि तिरुवुनम नक्षत्रम जजमान के द्वारा केसर जल। भारद्वाज गोत्रोत्पन्न रीतिका मेहरोत्रा जजमान के द्वारा केसर जल। कश्यप गोत्रोत्पन्न विवेक राय नन चाहल जजमान के द्वारा केसर जल। कश्यप गोत्रोत्पन्न दिलीप शर्मा जजमान के द्वारा केसर जल। कश्यप गोत्रोत्पन्न स्वस्तिका सिंह जजमान के द्वारा केसर जल। कश्यप गोत्रोत्पन्न सौम्य कांता लंका जजमान के द्वारा केसर जल।